ई दैवं तदोषतः सियाताधैवैते दूरं गमञ्ज्योतिघां ज्योतिरे कंतन्मे मनः शिवसंकल्पमस्तु यस्य स्मरण महात्रेणा जन्म संसार बन्धनात् विमुच्यते विष्णुदेवता अच्छा योगश्चागराणाम् देवा सर्वं कृष्णं मयम् जगद ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवत महापुरश से आज्ञया प्रवर्तम अद्य ब्रह्मणो ब्रह्मणोदिततीय प्राथे श्री शिवराहकलपे सप्तमें वैस्वतमंतरे अठा विंशतमे प्रथम कलिपथमचरणे जंबूदभी भूर्लोक भारतवर्षे भरतखंडे आरयावर्तेकशागतराष्ट्रदेशी कोमत्याः पश्चिमदिग्भागे अमरेलीमण्डलान्तर्गत तथास्तु विद्यापीठप्राङ्गणे प्रेममन्दिरसमीपे विघ्नमण्डपस्तुते विक्रमसंवत्सर श्रीद्विसहस्र एकाशीतिशाके एकोनविंशतिच्चचत्वारिंशत् प्रभवादिषष्टि शुष्त संवत्सराणां मध्ये वर्तमाने सिद्धार्थिनां संवत्सरे श्रीसूर्य उत्तरायणे वर्षाऋतौ मासे श्रावणमासे शुभे शुक्लपक्षे अद्य दशम्यां शुभपुण्यतिथौ अद्य चन्द्रवासरे एवं गुणविशेषेण विशिष्टायां शुभपुण्यतिधौ मुम्बय इति शुभस्थानस्थितवत् काश्यपगोत्रस्य श्रीमन् हेतभाई चिमनलाल् श्रीटाङ्क् तस्य जन्मदिननिमित्ते एभिर्ब्राह्मणैः वा ऋषिकुमारैः द्वारा माध्यमेन अद्यदिने नित्यवैष्णदेवयज्ञकर्म तथा च श्रीमद्भागवतमहापुराणस्य कोऽपि एकाध्यायस्य यागाख्यं करमाहं करिष्ये तन्मे मनः शिवसङ्कल्पमस्तु